ఈరోజు అథర్వవేద పారాయణ యజ్ఞంలో 3వ రోజు సాయంకాలం 613వ మంత్రం నుండి మొదలుపెట్టి మనము ఆవు పిలుస్తాము. అందరూ స్వాహాకారం చెప్పండి. వేదము సమస్త సత్య విద్యల గ్రంథము. వేదమును చదువుట, చదివించుట, వినుట, వినిపించుట మానవులందరికీ పరమధర్మము. ఇప్పుడు మంత్రపాఠ చేద్దాం. ఓం యాంత్వా గంధర్వో అఖనద్వరుణాయ మృతభ్రజే తాం త్వా వయం ఖణామస్యోషధిం క్షేపహర్షణీం స్వాహా. ఓం ఉదుషా ఉదుసూర్య ఉదిరం మామకం వచః ఉదేజతు ప్రజాపతిర్వృషా శుష్మేన వాజినా స్వాహా. ఓం యథాస్పతే విరోహతో హితస్తమివానగి తతస్తే శుష్మవత్తరమియం కృణోత్వోషధిః స్వాహా. ఓం ఉచ్చుష్మౌషధీనాం సారఋషభాణాం సంపుంసామింద్రవృష్ణమస్మిన్ దేహి తనూవశిన్ స్వాహా. ఓం అపామ్రసః ప్రథమజోధో వనస్పతీనాం ఉదరసోమస్య భ్రాతా స్యుతాభ్రమసి వృష్ణ్యం స్వాహా. ఓం అద్యాగ్నే అద్య సవితరద్య దేవి సరస్వతి అద్యాస్య బ్రహ్మణస్పతే ధనురివాతానయాపసః స్వాహా. ఓం ఆమన్వమితే వసో అధిజ్ఞామివ ధన్వని క్రమస్పర్శ ఇవ రోహితమనవగ్రాయతా సదా స్వాహా. ఓం అశ్వశ్వాశ్వకరస్యాజస్య పేత్వస్య చ అధరుషభస్య ఏవానాసానస్మిన్ దేహి తనూవశిన్ స్వాహా. ఓం సహస్రశృంగో వృషభో యః సముద్రాదుతమాచ తేనా సహస్యేనా వయం నిజనా స్వాపయామసి స్వాహా. ఓం న భూమిం వాతో అతివాదినాదిరక్షతి రక్షణ స్త్రియశ్చ సర్వాః స్వాపయాసు నశ్చేంద్ర సఖాచరం స్వాహా. ఓం ప్రోషేషయా సల్వేషయా నారీయావహ్యశీవరీః శ్రియో యాః పుణ్యగంధయస్తా సర్వా స్వాపయామసి స్వాహా. ఓం ఏ జదేజదజగ్రభం రక్షో ప్రాణమజగ్రభం అంగాన్యజగ్రభం సర్వా రాత్రీనామతి శర్వరే స్వాహా. ఓం య ఆసేయశ్చరతి యశ్చ తిష్టన్ విపశ్యతి తేషాం సందద్భో అక్షీణీయజేదం హర్మ్యం తథా స్వాహా. ఓం స్వప్తు మాతా స్వప్తు పితా స్వప్తుష్వా స్వప్తు విశ్వతిః స్వపనస్య జ్ఞాయయః స్వప్తయమభితో జనః స్వాహా. ఓం స్వప్న స్వప్నాభికరణేన సర్వం విశ్వాపయాజనం ఓత్సూర్యమన్యాన్ సాపయామ్యుషం జాగృతాదహమింద్ర ఇవారిష్టో అక్షతః స్వాహా. ఓం బ్రాహ్మణో యజ్ఞే ప్రథమో దశశీర్షో దశాస్యః స సోమం ప్రథమః పౌషచకారారస సంవిశం స్వాహా. ఓం యావతీ జావా పృథివీ వరిమ్నా యావత్ సప్త సింధవో వితశ్చిరే వాచం విషస్య రోషణీం నామితో నిరవాదిశం స్వాహా. ఓం సుపర్ణస్త్వా గరుత్మాన్ విష ప్రథమమావయత్ మామీమదో నారూరుపహుతాస్మా అపవాపితుః స్వాహా. ఓం యస్త ఆస్యత్ పంచాంగులిర్వక్త్రాచ్చిదధిస్థన్వనః अपस्कम्भस्य शल्याङ्गिरभवोऽहं
विषं स्वाहा ॐ शल्याद्विषं निरवोचं प्राञ्जनादुतपर्णदेः अपष्टाशृङ्गातुल्मलान्निरवोचमहं विषं स्वाहा ॐ अरसस्त ईशो शल्यो धोते अरसं विषम् उदारसस्य वृक्षस्य धनुष्टे अरसारसं स्वाहा ॐ ये अभीषण्ये अधिहन्या आस्यन्ये अवासृजन् सर्वे ते वध्रयः उदावद्भिर्विषगिरीकृतः स्वाहा ॐ वध्रयस्ते कलितारो वध्र्यस्त्वमस्योषधे वध्री सपर्वतो गिरिर्यतो जातमिदं विषं स्वाहा ॐ वारिदं वारियातै वर्णावत्यामधि तत्रामृतस्यासिक्तं तेनाते वारये विषं स्वाहा ॐ अरसं राज्यं विषमरसं यदुदीक्ष्यम् अभेदमधराज्यं करम्भेन विकल्पते स्वाहा ॐ करम्भं कृत्वा तिर्यं दीवस्वागमुदारथिं शुरागिरत्वा दुष्टनो यक्षिवांसनरूरपः स्वाहा ॐ विजयमदं मदावतीशरमिव पातयामसि कृत्वा चरुमिव येषन्तं वचसा स्थापयामसि स्वाहा ॐ परिग्रामविवाचितं वचसा स्थापयामसि तिष्ठा वृक्ष इव स्त्राम्यभ्युपातेन रूपः स्वाहा ॐ पवस्तैस्त्वा पर्यक्रीणन् धूषेभिरजिनैरुत प्रक्रीडसि त्वामुषेभिपातेन रूपः स्वाहा ॐ अनागायेव प्रथमायानि कर्माणि चक्रिरे वीरानो अत्र माधवन्तत्वगेतत्पुरोदधे स्वाहा ॐ भूतो भूतेषु भय आदधातुलिङ्गभूतानामधिपतिर्बभूव तस्य मृत्युश्चरति राजसूयं स राजा राज्यमनुमन्यतामिदं स्वाहा ॐ अभिप्रेहि मापवेन उग्रश्चेत्ता सपत्नः आदिष्टमित्रवर्धन तुभ्यं देवा अधिब्रुवन् स्वाहा ॐ आदिष्टन्तं परिविश्वे अभूषं श्रियं वसानश्चरति स्वरोचिः महत्तद्मृष्टो असुरस्य नामा विश्वरूपो अमृतानितस्थो स्वाहा ॐ याभ्यो अधिवैयाभ्ये विक्रमस्व दिशो महीः विशस्वा सर्वा वाञ्छन्त्वापो दिव्याः पयस्वतीः स्वाहा ॐ या आपो दिव्याः पयसा मदन्त्यन्तरिक्ष उत वा पृथिव्याम् तासां वा सर्वासामपामभीषिञ्चामि वर्चसा स्वाहा ॐ अभित्वा वर्चसा सिन्नच्छन्नापो दिव्याः पयस्वतीः यथा सौमित्रवर्धनस्तथा त्वा सविताकर स्वाहा ॐ येना व्याघ्रं परिषस्व जानाः सिंहं हिन्वन्ति महते सौभगाय समुद्रं न सुभुवस्तस्तिवां संवर्भज्यन्ते दीपिनमस्वन्तः स्वाहा ॐ ये हि जीवं त्रायमानं पर्वतस्यास्य क्षम्यं विश्वेभिर्देवै दत्तं परिधर्जीवनायकं स्वाहा ॐ परिपानं पुरुषाणां परिपानं गवामसि अश्वानामर्वतां परिपानाय तस्तिते स्वाहा ॐ उदासि परिपानं यातु जम्भनमाञ्जन उदामृतस्य त्वं वेत्थातो असि जीवभोजनमतो हरितभेषजं स्वाहा ॐ यस्याञ्जना प्रसर्पस्यङ्गमङ्गं परुष्वरुः ततो यक्ष
यक्ष्मं विवादसा उग्रे मध्यमशीरिव स्वाहा ॐ नैनं प्राप्नोति शपथो न मृत्यानाभिशोचनं नैनं विस्कन्धमश्नुते यस्त्वाभिपत्याञ्जना स्वाहा ॐ असन्मन्त्रा दुष्वक्या दुष्कृता चमलादुता दुर्भातश्चक्षुषो घोरा तस्मान्नापाह्याञ्जना स्वाहा ॐ इदं विद्वानाञ्जना सत्यं वक्ष्यामि वानृतं सनेयमश्वं कामहमात्मानं तव पूरुष स्वाहा ॐ त्रयोदासाञ्जनस्य तक्मा बलासादहि वशिष्ठा पर्वतानां कृतमुन्नाम ते पिता स्वाहा ॐ यदाञ्जनं त्रैककुलं जातं हिमवतस्परि यातोश्च सर्वाञ्जं भयं सर्वाश्च यातु धान्यः स्वाहा ॐ यदि वासि त्रैककुलं यदि वा मुनमुच्यसे उभे ते भद्रेणामीताभ्यां नः साभ्याञ्जना स्वाहा ॐ वाताजातो अन्तरिक्षा विद्युतो ज्योतिषस्परि स नो हिरण्यदाः शङ्खा कृशनावामहसः स्वाहा ॐ यो अग्रतो रोचनानां समुद्रादधिजज्जिषे शङ्खान् हत्वा रक्षांस्य त्रिनो विचहामहे स्वाहा ॐ शङ्खेनामी वाममतिं शङ्खेनोतससान्वाः शङ्खो नो विश्वभेषः कृशनापात्मंहसः स्वाहा ॐ दिविजातः समुद्रजः सिन्धुतस्पर्याभृतः स नो हिरण्यदाः शङ्ख आयुष्प्रतरणो मणिः स्वाहा ॐ समुद्राजातो मणिर्वृत्रातो दिवाकरः सो अस्मान् सर्वदा पातु हेत्या देवासुरेभ्यः स्वाहा ॐ हिरण्यानामेकोऽसि सोमा त्वमधिजज्जिषे रथे त्वमसि दर्शता शुभो रोचनस्त्वं प्रण आयुषितारिष स्वाहा ॐ देवानामस्ति भूषणं बभूव तदात्मन्वच्चरत्यप्सन्तः ते भद्रां यायुषे वर्चसे बलाय दीर्घायुत्वाय शतशारदाय राक्षणस्त्वाभिरक्षतु स्वाहा ॐ अनड्वाङ्गाधार पृथिवीमुदद्यामनड्वाङ्गाधारोऽनन्तरिक्षम् अनड्वाङ्गाधार प्रदिशा षडुर्वीरनड्वाङ् विश्वं भुवनमाविवेश स्वाहा ॐ अनड्वानिन्द्र सपशुभ्यो विचष्टे त्रयान् चक्रो विनिमीते अध्वनः भूतं भविष्यद्भुवनादुहानः सर्वा देवानां चरतिवराणि स्वाहा ॐ इन्द्रो जातो मनुष्येष्वन्तर्घर्मस्तप्तश्चरति शोषुचानः सुप्रजाः सन्त्यमुदारेण पश्यव्यो नास्नीयारणुभो विजानन् स्वाहा ॐ अनड्वादुहे सुकृतस्य लोकयेनं ध्याययति पवमानः पुरस्तात् पर्जन्यो धारा मरुता ऊर्ध्वो अस्य यज्ञापयो दक्षिणादोः अस्य स्वाहा ॐ यस्य नेशे यज्ञपतिर्न यज्ञो नास्य धातेशेन प्रतिगृहीता यो विश्वजिद्विश्वभृद्विश्वकर्मा कर्मं नो ब्रूतयतमश्चतुष्पा स्वाहा ॐ येन देवाः स्वरारुरुहुर्वीत्वा शरीरममृतस्य नाभिं तेन गेष्मसुकृतस्य लोकं घर्मस्य व्रतेन तपसा यशस्य वः स्वाहा ॐ इन्द्रो रूपेणाग्निर्वहेन प्रजापति परमेष्ठिविरा विश्वानरे अक्र
यक्रमत वैश्वानरे यक्रमतानडु यक्रमत सोद्रुमहयत सोधारय स्वाहा मध्यमेतदनडु अनडुडुहो यत्रैषवः आयितः एतावदस्य प्राचीनं यावान् प्रत्यं समाहितः स्वाहा यो वेदानडुहो दोहान् सप्तानुपदस्वतः प्रजां च लोकं प्राप्नोति तथा सप्तर्षयो विदुः स्वाहा श्रीमवक्रामन्दिरां जङ्गमयुधुभिरदं श्रेणानड्वाङ्गीलारं गीनाशश्चाभिगच्छत स्वाहा द्वादशवायेता रात्रिर्वत्या आहु प्रजापतेः तत्रोपब्रह्म यो वेद तद्वा अनडुहो व्रतं स्वाहा दुहे सायं दुहे प्रातर्दुहे मध्यं दिनं परि दोहे अस्य संयन्ति तान् विद्वानुपदस्वतः स्वाहा रोहण्यसि रोहण्यस्त्रकृष्णस्य रोहणि रोहयेदरुन्धति स्वाहा यत्तेरिष्टं यत्तेदुत्तमस्ति वेष्टं तदात्मनि धाता तद्भद्रया पुनासं ददतु वर्षा परुः स्वाहा सन्ते मज्जा मज्जा भवतु समुदे वर्षा परुः सन्ते मांसस्य विस्रस्तं समस्त्यपि रोहतु स्वाहा मज्जा मज्जा सन्धीयतां चर्मणा चर्म रोहतु आश्रुक्ते अस्ति रोहतु मांसं मांसेन रोहतु स्वाहा लोमना संकल्पया त्वचा संकल्पया त्वचम् आश्रुक्ते अस्ति रोहतु छिन्नं सन्धेयोषधे स्वाहा स उत्तिष्ठ प्रेहि प्रद्वारतः सचक्रः परिः सुनाभिः प्रतिष्ठोद्वः स्वाहा यदि कर्तं पतित्वा संशश्रेय इवाश्मा प्रभृतो जघान रुभो दधस्येवाङ्गानि सन्ददतु परुषा परुः स्वाहा उददेवावहितं देवामुन्नयथा पुनः उदागश्चक्रुशं देवा देवा जीवयथा पुनः स्वाहा द्वाविमौ वातौ माता सिन्धोरापरावतः दक्षं ते अन्य आवातु यन्यो वातु यद्गपः स्वाहा आवात वाहि भेषजं विवात वाहि यद्गपः त्वं हि विश्वभेषज देवानां दूतयीयसे स्वाहा त्रायन्तामिमं देवास्त्रायन्तां मरुताङ्गनाः त्रायन्तां विश्वाभूतानि यथायमरपा अस स्वाहा आत्वागमं छन्दादिभिरथो अरिष्टतातिभिः तक्ष्यं तवुग्रमाभारिषं परायक्ष्मं सुवामिते स्वाहा अयं मे हस्तो भगवानयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्मणः स्वाहा हस्ताभ्यां दशशाखाभ्यां जिह्वा वाचा पुरोगमी अनामयित्नुभ्यां हस्ताभ्यां ताभ्यां त्वाभिमृशामसि स्वाहा अजोभ्यग्निरजनिष्टशोकासो अपश्यज्जनितारमग्रे तेन देवा देवतारमायन्तेन रोहां दुर्वर्मेध्यासः स्वाहा ॐ क्रमध्वमग्निनानाकमुभ्यां हस्तेषु बिभ्रतः दिवस्पृष्टं स्वर्गत्वा विश्रा देवेभिरागं स्वाहा ॐ पृष्ठात् पृथिव्याः हमन्तरिक्षमारुह
ये विश्वतो धारं सुविद्वांसो वितेनिरे स्वाहा ॐ अग्ने प्रेहि प्रथमो देवतानां चक्षुर्देवानामुतमानुषाणां यक्षमाणां भृगुवि सजोषाः स्वर्यन्तु यजमानाः स्वस्ति स्वाहा ॐ अजामलक्ष्मी पयसा घृतेन दिव्यं सुपर्णं पयसं बृहन्तं तेन गेष्मा सुकृतस्य लोकं स्वरारोहन्तो अभिनाकमुत्तमं स्वाहा ॐ पञ्चोदनं पञ्चभिर्दद्योधन पञ्चथोत मोदनं राजां दिशि शिरो अजस्य देहि दक्षिणायां दिशि दक्षिणं देहि पार्श्वं स्वाहा ॐ प्रतीचां दिशि भसदमस्य देशुत्तरस्यां दिश्युत्तरं देहि पार्श्वम् ऊर्ध्वायां दिश्यजस्यानोकं देहि दिशि ध्रुवायां देहि पाजस्य मन्तरिक्षे मध्यतो मध्यमस्य स्वाहा ॐ श्रुतमजं श्रुतया प्रोन्नैः त्वचा सर्वैरङ्गैः सम्भृतं विश्वरूपं समुत्तिष्ठेतो अभिनाकमुत्तमं पद्भिश्चतुर्भिः प्रतितिष्ठदिषु स्वाहा ॐ समुत्पतन्तु प्रदिशो नभस्वतीः समभ्राणि वातजूतानि यन्तो महाशवस्य नदतो नभस्वतो वाश्रा आपा पृथिवीं तर्पयन्तो स्वाहा ॐ समीक्षयन्तु तविषाः सुरानवोपां रसावोषधीभिः सचन्तां वर्षस्य सर्गामहयन्तु भूमिं पृथग्ध्यायन्तामोषधयो विश्वरूपाः स्वाहा ॐ समीक्षयस्व गायतो नभासपां वेगासा पृथगुद्विजन्तां वर्षस्य सर्गामहयन्तु भूमिं पृथग्ध्यायन्तां विरुधो विश्वरूपाः स्वाहा ॐ गणास्वोपगायन्तु मारुताः पर्जन्यघोषिणः बृहत् सर्गार्षस्य वर्षतो वर्षन्तु पृथिवीमनु स्वाहा ॐ उदीरयतावनकः समुद्रतश्चोषो अर्को नभोत्पादयाथ मारुषभस्य नदतो नभस्वतो वाश्रा आपा पृथिवीं तर्पयन्तो स्वाहा ॐ अभिक्रन्दस्तनयादरोदधि भूमिं पर्जन्यपयसा समङ्घि त्वया सृष्टं बहुलमयितु वर्षमाशारैषी कृशगुरे त्वस्तं स्वाहा ॐ सम्भोवन्तु सुदानवावुत्सा जगरावुत वरुद्धिरच्युता मेघा वर्षन्तु पृथिवीमनो स्वाहा ॐ आशामाशां विद्योततां वातामातु दिशो दिशः मरुद्भिरच्युता मेघाः संयन्तु पृथिवीमनो स्वाहा ॐ आपो विद्युदभ्रं वर्षं सम्भोवन्तु सुदानवा उत्सा जगरावुत मरुद्भिरच्युता मेघाः प्रावन्तु पृथिवीमनो स्वाहा ॐ अवामग्निस्तनोभिः संविधानो यवोषधीनामधिपा बभूव स नो वर्षं वनुतां जातवेदाः प्राणं प्रजाभ्यो अमृतं दिवस्परि स्वाहा ॐ प्रजापति सलिलादा समुद्रादापहीरयन्नुदधिमर्दयाति प्रप्रायतां वृष्णो अश्वस्य रेतोर्वाङ्गेतेन स्तनयिद्मुनेः स्वाहा ॐ आपो निषञ्चन्नसुरापितानः श्वसन्तु गर्गरापां वरुणावनीचीरपसृज वदन्तु वृष्टिवाहवो मण्डोकायिनानो स्वाहा ॐ संवत्सरं शतयाना ब्राह्मणावतचारिणः वाचं पर्जन्यजन्वितां मण्डोका अवादिषुः स्वाहा
वनुध्वं वितरो मरुतां मनैक्षत स्वाहा महान्तं कोशमुदचाभिषिञ्च सविद्युतं भवतु वातु वातः तन्वतां यज्ञं बहुधा विसृष्टा आनन्दीनि ओषधयो भवन्तु स्वाहा ॐ बृहन्नेषामधिष्ठातान्तिकादिव पश्यति यस्तायन्मन्यते वरः सर्वं देवा इदं विदुः स्वाहा ॐ यस्तिष्ठति चरति यश्च वञ्चति यो निरायञ्चरति याप्रतङ्कं दोषं निषद्य यन्मन्त्रयेते राजा तद्वेद वरुणस्तृतीयः स्वाहा ॐ उदेयं भूमिर्वरुणस्य राज्य उतासो योर्बृहति दूरे अन्ता उदो समुद्रौ वरुणस्य कुक्षी उदास्मिन्नल्प उदके नीनः स्वाहा ॐ उदयोध्यामति सर्पात् परस्तान्न समुच्चाते वरुणस्य राजः दिवस्पशा प्रचरन्ति रमस्या सहस्राक्षो अधिपश्यन्ति भूमिं स्वाहा ॐ सर्वं तद्राजा वरुणो विचष्टे यदन्तरा रोदसी यत्परस्तात् सङ्ख्यातास्य निमिषो जनानामक्षाणि वक्षति विमुनोति तानि स्वाहा ॐ एते पाशा वरुण सप्त सप्त त्रेधा तिष्ठन्ति विशिता रुषन्तः छिनन्तु सर्वे अमृतं वदन्तं या सत्यवाद्यति तं सृजन्तु स्वाहा ॐ शतेन पाशैरभिदेहि वरुणैरम्मा ते मोच्यमृतवान् ऋचक्षः आसां काममुदरं श्रंश्रयित्वा कोश इवाभन्त परिकृत्यमानः स्वाहा ॐ यः समाम्यो वरुणो व्याम्यो यः सदेशो वरुणो यो विदेशः यो देवो वरुणो यश्च मानुषः स्वाहा ॐ तैस्त्वा सर्वैरभिष्यामि पाशैरसावामुष्यायणामुष्याः पुत्र तानुते सर्वाननुसन्दिशामि स्वाहा ॐ ईशानां वा भेषजानामुज्जेशारभामहे चक्रे सहस्रवीर्यं सर्वस्मावोषधे त्वा स्वाहा ॐ सत्यजितं शपथया वनिं सामानां पुनासरां सर्वासमघोषधीरितो नापारयादिति स्वाहा ॐ याशशापशपनेन याघं मोरमारधे यारसस्य हरणाय जातमारेभे तोकमत्तु सा स्वाहा ॐ यां ते चक्रुरामे पाते यां चक्रुर्नीललोहिते आमे मांसे कृत्यां यां चक्रुस्तया कृत्या कृतो जहि स्वाहा ॐ कौष्वप्यं नो जीवित्यं रक्षो अभ्रमरायः दुर्नाम्नीः सर्वा दुर्वाचसास्मन्नाशयामसि स्वाहा ॐ क्षुधामारं तृष्णामारमघोतामनपत्यताम् अपामार्गत्वया वयं सर्वं तदपमृज्महे स्वाहा ॐ तृष्णामारं क्षुधामारमधो अक्षपराजयम् अपामार्गत्वया वयं सर्वं तदपमृज्महे स्वाहा ॐ अपामार्गवोषधीनां सर्वासामेकयिद्वशि तेन ते मृज्म आस्थितमघत्वमगदश्चर स्वाहा ॐ तुतामया वरदा वेदमादा प्रचोदयन्तां पावमाणि द्विजानाम् आयु प्राणं प्रजां वशुङ्गीतिं द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकम्